इदानीम् अस्माकं कारकप्रकरणस्य लघुशब्देन्दुशेखरग्रन्थस्य प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रस्य व्याख्यानं प्रचलत् वर्तते। तत्र इदानीं नागेश मतस्य व्याख्यानम् अस्माभिः द्रोणत्वविषये क्रियते। यथा ग्रन्थं तत्र आचार्य नागेशः लिखति पंक्तिं द्रोणत्वादि प्रवृत्तिनिमित्तकानां द्रोणादि शब्दानां परिमाणत्वेन परिमाणमपि लिंगवद विशेष्यान्वयर्थः इति अस्माकं मूलग्रन्थः शेखरग्रन्थः। इदानीम् अस्य ग्रन्थस्य उत्थानं किमर्थं किं प्रयोजनकः अयं ग्रन्थः? तदानीं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमास्मिन् सूत्रे प्रवृत्तिनिमित्त तदाश्रयः इति प्रातिपदिकार्थशब्देन आचार्येण श्रीमता नागेशेन अकारि। तत्र यथास्माकं लिंगं किं करोति विशेषतया अन्वेति। तत्र कदाचित् तटशब्देन पुंस्त्वस्य भानं, कदाचित् स्त्रीत्वस्य, कदाचित् नपुंसकत्वस्य भानं भवति। एवं तटतटत्व प्रवृत्ति निमित्त तदाश्रयः यः तटशब्दः तदतिरिक्ताः इति अर्था भवन्ति इति कृत्वा प्रातिपदिकार्थेन उभयस्मिन् पक्षे नास्ति गतार्थता। तथा च कृष्णशब्दा यथा कृष्णत्व तस्य कृष्णत्वं प्रवृत्तिनिमित्तं तदाश्रयः कृष्णः, तदतिरिक्तः तत्र पुंस्त्वादिकं। प्रातिपदिकार्थेन नागेशमते नास्ति गतार्थता। तत्र प्रथमाकरणाय लिंगग्रहणं सार्थकं सप्रयोजनकम् इति वयं जानीमः। सम्प्रति प्रातिपदिकात् लिंगपरिमाणवचनमात्रे प्रथमा इत्यत्र यद्वर्तते परिमाणग्रहणं, तस्य परिमाणग्रहणस्य अत्र प्रयोजनं प्रतिपादयति आचार्यः। यथास्माकं खलु लिंगं लिंगबोधकः शब्दः तत्तत् प्रत्ययबलात् तं तं अर्थम् अनुधावति। ते च प्रवृत्तिनिमित्त आश्रयात् व्यतिरिक्ताः इति व्यतिरिक्तत्वात् प्रातिपदिकार्थेन नास्ति गतार्थता। लिंगग्रहणं तत्र खलु सार्थकं भवति। तदेव अत्र दृष्टान्तीकृत्य वदति लिंगवद विशेष्यान्वयी अर्थः इति।
उच्यते आचार्येण नागेशेन द्रोणत्वादि प्रवृत्त निमित्तकानां द्रोणादि शब्दानां इति लिखति। तत्र अस्माकं द्रोण शब्दा अनेकार्थकः। यदा द्रोणनाम काकः, द्रोणशब्देन द्रोणाचार्यः, द्रोणपदेन अस्माकं परिमाणम् इति द्रोणशब्दस्य बहवार्थकत्वं दृश्यते। तथापि अत्र परिमाण यद्वर्तते अस्माकं ग्रहणं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा इत्यत्र परिमाणपदेन कः अर्थः गृहीतः, परिच्छेदकः अर्थः गृहीतः। तथा च द्रोणशब्दः अत्र द्रोणत्वं तद्व्यतिरिक्तम् अर्थं ब्रूते परिमाणत्वम्। तच्च परिमाणत्वं नास्माकं लिंगम नापि यादृशः प्रातिपदिकार्थपदेन अर्थः गृहीतः प्रवृत्तिनिमित्त तदाश्रयः परिमाणत्वस्य अधिकदेशवृत्तित्वात् इति कृत्वा द्रोणशब्दस्य प्रवृत्तिनिमित्तं न परिमाणत्वम्। अतः अत्र प्रवृत्तिनिमित्ता वर्तते अस्माकं द्रोणत्वं, तदाश्रयः द्रोणः। ततः खलु अत्र अधिकः अस्माकम् अर्थः भासते परिमाणत्वं परिमाणरूप। तच्च परिमाणम् अतः प्रातिपदिकार्थेनापि नात्र प्रथमा सिद्धा नापि अस्माकं लिंगग्रहणेन अत्र प्रथमा सिद्धा। अतः तत्र प्रथमा संपादनाय प्रथमा जननाय अस्माकं महर्षिणा पाणिनिना ससूत्रे परिमाणग्रहणं कृतम्। तदेव निरूपयति अस्माकम् आचार्यः द्रोणत्वादि प्रवृत्तिनिमित्तकानां द्रोणत्वं निमित्तं येषां शब्दानां ते शब्दा द्रोणत्वादि प्रवृत्तिनिमित्तकाः तेषां द्रोणत्व प्रवृत्तिनिमित्तकानां द्रोणादि शब्दानां दौर्णखारी आढक आदिपदेन एतेपि सर्वेपि शब्दात्र ग्राह्याः। अतः द्रोणादि प्रवृत्तिनिमित्तकानां द्रोणादि शब्दानां द्रोणत्वेन द्रोणो अर्थः परिमाणत्वेन परिमाणमपि द्रोणशब्दः ब्रूते। अत्र परिमाणपदेन यदा आचार्य भट्टोजीदीक्षितस्य मत उपस्थापन काले परिमाण शब्दस्य कार्थः परिमाणपदेन कीदृशार्थात्र वाच्यः अयं सर्वोपि अर्थासमाभिः यदा भट्टोजीदीक्षितस्य मतनिरूपण काले अस्माभिः प्रतिपादितः ततः अवश्यमेव भवद्भिः अवगन्तव्यः। इदानीं द्रोणत्वादि प्रवृत्तिनिमित्तक शब्दानां द्रोणादि शब्दानां परिमाणत्वेन परिमाणमपि इति कथयति अर्थः वर्तते। एतावता द्रोणत्वाद् अतिरिक्तं वर्तते परिमाणत्वं, तच्च परिमाणत्वं नास्माकं लिंगान्तः पाति। अतः लिंगग्रहण यथा लिंगवद कथयति विशेष्यान्वयी यथा अस्माकं लिंगवद दृष्टान्त कृष्ण शब्दः वर्तते। चिन्तयन्तु, कृष्ण शब्द जन्मजा प्रतीति विषयकः का वर्तते अस्माकं लिंगमपि तत्र विशेषणतया अन्वेति।
तादृश लिंगवद विशेषान्वयी यथास्माकं लिंगम विशेषे अन्वेति यथा कृष्ण शब्दः वर्तते। कृष्ण प्रातिपदिकजन्य प्रतीति विषयस्य लिंगस्य कुत्र यथा कृष्ण शब्दः कृष्ण शब्दजन्य प्रतीति विषयीभूतस्य लिंगस्य पुंस्त्वस्य कुत्र विशेषणतया भानं वर्तते। कृष्ण शब्दे विशेषणतया भानं भवति। कृष्ण शब्दे सः तल्लिंगम् अन्वेति। विशेष्यः अस्माकं कृष्णः तस्मिन् तद्लिंगम् अन्वेति पुंस्त्वम् अन्वेति। अतः लिंगवद विशेष्यान्वयी तथैव अस्माकम् अत्र द्रोणशब्दः इति उच्यमाने। किमुच्यते अस्माकं द्रोणशब्दः। अत्र द्रोणशब्दे इति उच्यमाने द्रोणशब्दजन्यप्रतीतौ किं किं भासते यथा कृष्णशब्दजन्य प्रतीति विषयीभूतो अर्थात् कृष्ण कृष्णत्वं तदतिरिक्ता अर्था पुंस्त्वं तच्च पुंस्त्वं कृष्णे इति विशेषणभूतं तदवत् प्रकृतेऽपि द्रोणशब्दः तत्र द्रोणशब्दजन्यया प्रतीति तस्यां प्रतीतौ द्रोणद्रोणत्वं तदपेक्षया परिमाणत्वमपि तत्र भासते। किं भवति परिमाणत्वमपि तत्र अधिकतया भासते। अतः तत्र प्रातिपदिकार्थेन प्रथमार्थः न सम्भवति लिंगग्रहणेनापि तत्र प्रथमा न सम्भवति। अतः तत्र किं कर्तव्यं परिमाणग्रहणं कर्तव्यम्। किं करणीयं परिमाणग्रहणं कर्तव्यं तदेव कथयति। अतः इति परिमाणत्वेन परिमाणमपि लिंगवद विशेषान्वयी यथास्माकं लिंगं किं करोति विशेषी कृष्णादौ अन्वेति तदवद परिमाणत्वमपि द्रोणादौ अन्वेति तच्च परिमाणत्वं द्रोणत्व प्रवृत्ति निमित्तात् अतिरिक्तभूतं वर्तते। लिंगादपि अतिरिक्तं वर्तते। न प्रातिपदिकार्थपदेन अस्य परिमाणस्य ग्रहणं न सम्भवति एवञ्च लिंगग्रहणेनापि तत्र न सम्भवति। अतः परिमाणग्रहणं कर्तव्यं। तथा च अत्र परिमाणग्रहणं कृते नागीसमते परिमाणे अर्थे प्रथमा न प्रातिपदिकार्थे एव प्रथमाया। कट्टोय दीक्षितस्य मते तु प्रातिपदिकार्थापेक्षया प्रातिपदिकार्थे परिमाणे विद्यमानात् प्रातिपदिकात् परिमाणे प्रथमः। अत्र न परिमाणे विद्यमानात् प्रातिपदिकात् प्रातिपदिकार्थे प्रथमः इति आचार्य नागेशस्य मतं वर्तते। तदेव इदानीम् उपपादयति। अतः अत्र या द्रोणत्वादि वर्तते अस्माकम् इदानीं परिमाणग्रहणं कृतं तदानीं द्रोणत्व शब्दः कः तर्हि द्रोणत्व अत्र कम् अर्थं ब्रूते तदानीं कश्चन वदति द्रोणशब्दः द्रोणत्वन्नाम एकः कल्पः जातिविशेषः बहुषु इति एकः पक्षः। अपरः पक्षः वर्तते द्रोणत्वम् अखण्डोपाधिः। तत्र अखण्डोपाधिः द्रोणत्व इति उच्यते। यस्य खण्डनं नाम स्वतन्त्रतया निरूपणं लक्षणादिकं न सम्भवति इति एकः कल्पः स अखण्डोपाधिः। अतः अत्र द्रोणत्व या वर्तते धर्मः तस्मिन् द्वौ पक्षौ एकः पक्षः अखण्डोपाधि अयम् अस्माकं द्रोणत्वादिकम् अपरः जातिविशेष। यतो हि द्रोणत्वं किमस्ति अस्माकं यत्ता तदेव सदृतने लिखितमासीत् यत्ता विशेषावच्छिन्न पलालादि परिच्छिन्न धान्यादि परिच्छेदकत्व समानाधिकरण धर्मः तथा ब्राह्मणत्व समानाधिकरण धर्मः मनुष्यात्वादिकं तथैव यत्ता विशेषावच्छिन्नजा पलालादि परिच्छिन्न जो धान्यादिकं तद परिच्छेदकत्व समानाधिकरण धर्म विशेषः अस्माकं किं वर्तते तच्च अस्माकं परिमाणत्वम् अत्र ग्राह्यम्।
यद्यपि अस्माकं काकादिवाचकाया शब्दा या काकवाचका द्रोण शब्दः तस्य परिमाणग्रहणेन प्रथमान कार्या तत्र काकार्थवाचकः द्रोणाचार्य अर्थवाचकः द्रोणपर्वतवाचकः या अस्माकं द्रोणशब्दः वर्तते तत्र तु लिङ्गग्रहणेन प्रथमा कार्या केवलं यत्र द्रोणशब्दः अस्माकं परिमाणं ब्रूते तदानीं परिमाणग्रहणेन तत्र प्रथमा कार्या यत्र अस्माकं किं भवति यत्र अस्माकं द्रोणशब्दः काकस्य बोधकः द्रोणशब्दः द्रोणाचार्यस्य बोधकः द्रोणशब्दः अस्माकं पर्वतस्य बोधकः तदानीं केन प्रथमा कार्यः लिङ्गग्रहणेन न तु परिमाणग्रहणेन इति अवश्यमेव ध्यानं देयं तत्र च अस्माकम् अतः इति कृत्वा अतः तत्र अतएव तत्र लिखति अस्माकं चन्द्रकारः तत्र काकादिवाचकस्य तु लिङ्गाधिक्येव उदाहरणत्वमेव इदानीम् एवञ्च अतः द्रोणादि प्रवृत्ति निमित्तकानां द्रोणादि शब्दानां परिमाणत्वेन परिमाणवत् लिङ्गवत् विशेषान्वयी अर्थः एवं किं फलितार्थं तदेव एवञ्च लिङ्गवत् प्रातिपदिकार्थत्वा अभावात् यथा अस्माकं लिङ्गं पुंस्त्वं स्त्रीत्वं नपुंसकत्वम् इति अस्माकं लिंगम यद्वर्तते तच्च लिंगम न प्रवृत्ति निमित्त तदाश्रयात् अतिरिक्त भूतं वर्तते कृष्णादिस्थलेषु यत्र प्रवृत्ति निमित्तकं नपुंसकत्वं नपुंसक शब्दत्तु नपुंसक शब्दात् प्रातिपदिकार्थेन प्रथमा स्त्री शब्दात् प्रातिपदिकार्थेन प्रथमा एवं च पुं शब्दात् प्रातिपदिकार्थेन प्रथमा परन्तु कृष्णः श्रीः ज्ञानम् इत्यादि स्थलेषु तु अस्माकं किं करणीयं भवति तत्र तु प्रथमा लिङ्गाधिक्येन लिङ्गग्रहणेन भवति तदेव कथयति लिङ्गवत् प्रातिपदिकार्थत्वाभावात् लिङ्गवत् लिङ्गवत् नाम लिङ्गेन तुल्यं लिङ्गवत् तेन तुल्यं क्रिया चेत् तद्वत् कथयति सादृश्यर्थे यथा लिंगम प्रातिपदिकार्थत्वेन गतार्थं न भवति लिंगग्रहण सामर्थ्यात् लिंग बोधकादपि शब्दात् किमस्माकं प्रवृत्ति निमित्त अतिरिक्त लिंग बोधकादपि शब्दात् प्रथमा यथा जायते तदवत् प्रातस्य नाम परिमाणस्य प्रातिपदिकार्थत्वाभावात् प्रातिपदिकार्थत्वं नाम पारिभाषिक प्रातिपदिकार्थत्वाभावात् प्रवृत्ति निमित्त तदाश्रय रूप प्रातिपदिकार्थत्वाभावात् प्रातिपदिकार्थत्व प्रातिपदिक जन्य प्रतीति विषयी भूतार्थत्वाभावात् परिमाण ग्रहणं भगवता पाणिनिना प्रातिपदिकार्थ लिंग परिमाण वचन मात्र इति सूत्रे परिमाण ग्रहणं कृतम् अर्थात् परिमाण घटितं सूत्रम् आचार्येण कृतम् इदानीं अपरः समस्या आगता यदा द्रोणशब्दः कस्य बोधकः परिमाणस्य बोधकः वर्तते किं वर्तते अस्माकं परिमाणस्य बोधकः तदानीं किं वदन्ति अस्माकं द्रोणः परिमाणम् इति कथं द्रोणः स्वयमेव परिमाणत्वं ब्रूते यथा तरी कथम अत्र द्रोणः परिमाणम् इति कथम परिमाण यदि द्रोण शब्दार्थ परिमाण विवर्तते तरी द्रोण परिमाण सह प्रयोगानुपत्ति यथा पर्यायवाचीनां घटः कलशः इति न प्रयुज्यते तथा इदानीं द्रोणः परिमाणम् इति कथं प्रयुज्यते तथा घटकलशः इति वत् तदानीम् आचार्य ब्रवीति इति प्रयोगस्य उपपत्तिं वदति अयं खलु द्रोणः परिमाणम् इति कथं प्रयोगः भवति प्रयोग साधुत्वं बोधना इदानीं प्रवृत्तः
अस्माकम् आचार्यनागेशः। द्रोणः परिमाणम् इत्येष तु द्वौ ब्राह्मणौ इतिवत प्रयोगः। कथयति यथास्माकं ब्राह्मणौ इत्यत्र ब्राह्मण पदोत्तर यद वर्तते अविभक्ति तया द्वित्वम् उक्तं तर्हि ब्राह्मणौ पुनः द्वित्युक्तेपि द्वैध शब्दस्य प्रयोगः इति कथम्। लोके अयं प्रयोगः अत्यंत प्रसिद्धतमा। द्वौ ब्राह्मणौ किं वक्तव्यमासीत् ब्राह्मणौ इति कृत्वा द्वौ ब्राह्मणौ इति कथं वदति किंच द्विशब्दात् अविभक्ति कुतः उक्तार्थान् इति कृत्वा अतः अत्र यथा द्योतकवाचकयोः द्वौ इत्यत्र वाचकम् अस्माकं द्विशब्दा अव इति अस्माकं किं वर्तते द्योतकः। अतः द्योतकवाचकयोः यथा सा प्रयोगो दृश्यते। ब्राह्मणौ इत्यत्रापि अस्माकं प्रातिपदिकस्यैव स्वार्धलिङ्ग संख्या इति पंचकं प्रातिपदिकार्थ इति पक्षे तत्र अस्माकं किमागच्छति प्रातिपदिकार्थेनैव तत्र अस्माकं ब्राह्मण अर्थ आगता। तदुत्तर ब्राह्मणे पदेन ब्राह्मण प्रातिपदिकेनैव संख्या उक्तः अतएव विभक्ति द्वितीका। अतः यथा ब्राह्मण पद प्रातिपदिक उत्तर अविभक्ति आयाति इति कृत्वा एकं व्याख्यानम् उपलभ्यते। यथात्र द्योतकवाचकयोः अस्माकं सह प्रयोगः दृश्यते तद्वत् अत्रापि अस्माकं किं भवति सह प्रयोगो भवति। किं भवति सह प्रयोगो भवति। तदेव कथयति बादोऽयं तदर्थं कथयति द्वौ ब्राह्मणौ इतिवत् प्रयोगः इति यत् प्रयोगो भवति तदानीं कथयति यथा लोके तदवत् अत्रापि एकः प्रथमः कल्पः तत्र द्रोणः परिमाणं द्वौ ब्राह्मणौ इतिवत् यथा लोके प्रयोगः भवति तां लौकिकीं रीतिम् आदाय द्रोणः परिमाण इति परिमाणमिति प्रयोगः कृतः। अपरः कल्पः यतोहि द्रोणशब्दः नानार्थकः वर्तते। एकः द्रोणशब्दः काकस्य वाचकः, एकः द्रोणशब्दः द्रोणाचार्यस्य वाचकः, एकः द्रोणशब्दः द्रोणपर्वतस्य वाचकः, एकः द्रोणशब्दः परिमाणस्य वाचकः इति कृत्वा नानार्थकः अयं द्रोणशब्दः। तर्हि द्रोणः इति उच्यमाने अत्र भ्रमः स्यात्। कः अर्थात्र ग्राह्यः इति संदेहः स्यात्। अतः तादृश संदेह भञ्जनाय निराकरणाय आचार्य एवं प्रयोगः भवति द्रोणः परिमाणम्। कः प्रयोगः द्रोणः परिमाणम्। तदेव इदानीं तदेव इति द्रोणशब्दस्य अनेकार्थत्वाद् वा द्रोणशब्दः अनेकान् अर्थान् ब्रूते इति कृत्वा अत्र का अर्थात्र ग्राह्यः इति संदेहे परिमाणपदस्य उपादानं क्रियते तर्हि अस्माकं भ्रमस्य निवृत्तिर्जायते। भ्रमो न जायते इति कृत्वा अत्र अस्माकं कः प्रयोगः कृतः वर्तते द्रोण परिमाणम् इति कृत्वा परिमाणपदस्य द्रोणशब्देन सह यः प्रयोगः वर्तते तादृशप्रयोगस्य संगतिः इदानीम् उपपादिता। इदानीं सर्वं संगतिम् उक्त्वा द्रोणः परिमाणं द्रोणशब्दः तभी प्रातिपदिकार्थे प्रथमा समायाति इत्यपि प्रतिपादितम्। इदानीं मूलोक्तं तु न युक्तम्। यदस्माकं मूलोक्तं वर्तते इदानीं मूलरीत्या मूलनाम अत्र तात्पर्यमस्ति अस्माकं सिद्धान्तकौमुदी ग्रन्थे
किं वर्तते परिमाणग्रहणं किमर्थम् इष्ट शाब्दबोधलाभाय। यदि तत्र प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा अस्मिन् सूत्रे महर्षिणा पाणिनिना परिमाणस्य ग्रहणं न कृतं स्यात् तर्हि नियमः वर्तते नामार्थयोः अभेदातिरिक्तसम्बन्धस्य अव्युत्पन्नत्वात् नामार्थयोः भेदेन अन्वयस्य निराकाङ्क्षत्वात् इत्यपि अस्माकं न्यायस्य स्वरूपम् उपलभ्यते दिनकरादि ग्रन्थे। अतः इदानीं यदि द्रोणो व्रीहि इति खलु अयं यः प्रयोगः, तस्मिन् यदि सूत्रे परिमाणग्रहणं न क्रियते तर्हि प्रातिपदिकार्थे प्रथमा समायाति, तर्हि द्रोणप्रातिपदिकार्थस्य व्रीहप्रातिपदिकार्थे अभेदेन अन्वयो भविष्यति। समान भक्त्यंत नामार्थयोः तत्रापि साकांक्ष नामार्थयोः। नहीं गौ अश्वः अत्र न भवति शाब्दबोधः। गौरपि नामार्थः अश्वोपि तत्र न भवति। कुतः निराकांक्षता वर्तते। अतः प्रथमान्ते सत्यपि न भवति। अतः साकांक्ष स्थलं भवेत्। आकांक्षा योग्यता आसक्ति तात्पर्य शाब्दबोध सहकारी कारणानि सन्ति। तादृश स्थल विशिष्टे यदा प्रयोगः क्रियते यथा द्रोणो व्रीहि, अत्र यथा अश्वः गौः इति न संभवति। अश्वाभिन्ना गौ गवाभिन्नः वा अश्वः इति कथमपि न संभवति, बाधा वर्तते। तदवत् अत्रापि किं भविष्यति, द्रोणो व्रीहि इति उच्यमाने नहि द्रोणाभिन्ना व्रीहि व्रीहभिन्नः वा द्रोणः, यतो हि उभयोर्नामार्थयोः अभेदेन अन्वयः स्यात्। अतः तदर्थम् आचार्येण भट्टोजीदीक्षितेन विवरणं कृतं वर्तते। तत्र परिमाणग्रहणम् अस्माकम् इष्टशाब्दबोधलाभाय। तथा च तत्र परिमाणे विद्यमानात् प्रातिपदिकात् परिमाणे प्रथमा इति च वदति। यदा परिमाणे प्रथमा आगच्छति परिमाणं यः अर्थः सः इदानीं न प्रातिपदिकार्थः इति कृत्वा तस्मिन् प्रत्यार्थे प्रकृत्यर्थस्य अभेद संबंधेन यतो हि प्रकृति प्रत्ययो तत्र आगच्छति सामान्य विशेषयोरभेदः। तदनन्तरं प्रत्यार्थस्य परिच्छेद परिच्छेदक भावेन व्रीहौ इति लिखितं तेन विशेषणम् इति कृत्वा अत्र परिच्छेद परिच्छेदक भावेन व्रीहौ विशेषणम् इति विवेक इति मूलग्रन्थः। अस्माकं मूलग्रन्थः वर्तते द्रोणो व्रीहि इति परिमाणमात्रे प्रथमा द्रोणो व्रीहि द्रोणरूपं यद् परिमाणं तत् परिच्छिन्नो व्रीहि इत्यर्थः इति वाक्यार्थः द्रोणो इत्यस्य वाक्यस्य अर्थः। पुनः विवरणं करोति प्रत्यार्थे परिमाणे प्रकृत्यर्थो भेद संसर्गेण विशेषणं प्रत्यार्थस्तु परिच्छेद्य परिच्छेदक भावेन व्रीहौ विशेषणम् इति विवेक इति पंक्ति तत्रत्या वर्तते मूलग्रन्थस्य। कथं मूलोक्तं न युक्तम्, कुतः न मूलोक्तं युक्तं, यतो हि मूलोक्तं किमर्थं युक्तमासीत्, इष्टशाब्दबोध लाभार्थं युक्तमासीत्। परिच्छेद परिच्छेदक भाव संबंधेन विशेषण लाभाय अन्वय लाभाय तत्र मूलोक्तं युक्तमासीत्। इदानीं मूलोक्तं न युक्तं। कुतः न युक्तं, यतो हि इदानीं कथयति अभेद संबंधेनैव अन्वयः करणीयः। तथा च द्रोण शब्दस्य द्रोण परिमिते लक्षणा करणीया। तदानीं द्रोणो भी इत्यस्य अर्थः भविष्यति। द्रोणाभिन्नो व्रीहि इत्युक्ते द्रोण परिमिता भिन्नो व्रीहि नास्ति, न
नामार्थयो अभेदात् संबंधस्य अव्युत्पन्नत्वात् अस्याः व्युत्पत्तेः विरोधः तादविरोध परिहाराय परिमाणार्थे परिमाणे प्रथमा करणीया इति तु अर्थः न युक्तियुक्तः इति वदति। तथा च इदानीं स्वयमेव यथा तस्य आचार्यस्य नागेशस्य गुरुणा स्वकीये ग्रन्थे शब्दरत्ने द्रोणो व्रीहिम् आनय इत्यापत्तेः तामेव आपत्तिं या गुरुणा उक्ता ताम आपत्तिम इदानीं स्मरति इति द्रोणो व्रीहिम् आनय इत्यस्यापत्तेः तदा तत्र कथितम् अनभिधानात् एव वारणीयम् एतेषां प्रयोगाणां यः यद् आपादनं वर्तते तद् किं करणीयं तदा तद् अनभिधानादेव वारणीयम् तदेव अत्र कथयति इदानीम् अस्माकं द्रोणो व्रीहि इति कथम् इदानीं यतो यथा चिन्तयन्तु राज्ञः पुरुषः वर्तते कश्चन वदति राज्ञः पुरुषः इति उच्यमाने राज्ञः पुरुषम् आनय अयं प्रयोगः साधु यतो हि राजपदार्थस्य स्वस्वामिभाव संबंधेन पुरुष पदार्थे अन्वयः भेद संबंधेन अन्वयः राज अपि नामार्थ वर्तते पुरुष अपि नामार्थ तत्र तेन समान विभक्तिन्ता भावात् तदानीं तत्र भेद संबंधेन अन्वयो भवति। अपरः कल्पः कश्चन वदति नैव तत् प्रत्यार्थ माध्यमेन अन्वेति तत्र गसार्थः स्वस्वामिभाव संबन्धः तेन संबंधेन सा तत्र अन्वेति इति कृत्वा अपरः कल्पः भवतुना यः कल्पः भवेत् सः तथैव तिष्ठतु परन्तु यथा राज्ञा पुरुषा इत्यत्र भेद संबंधेन राजपदार्थस्य पुरुष पदार्थे अन्वये कृते सति विभिन्न विभक्त्यन्तस्य साधुत्वं भवति तथैव यत्र भेद संबंधेन अन्वयः तत्र विभिन्न विभक्त्यन्तस्यापि किं भविष्यति विशेष विशेषण मध्ये यद्यथा राज्ञः पुरुषः इति उच्यमाने खलु राजा तत्र वर्तते अस्माकं विशेषणं पुरुषः तत्र विशेषभूतः अत्र विशेष विशेषण मध्येपि तत्र किं समायाति विशेष विशेषण भावः वर्तते तथापि तत्र विरुद्ध विभक्त्यन्तस्यापि साधुत्वं वयं स्वीकुर्मः सर्वेपि दार्शनिकाः वयं तथैव इदानीं द्रोण शब्दस्य यदि परिच्छेद्य परिच्छेदक भावेन व्रीहौ अन्वयः स्यात् यथा राजपदार्थस्य पुरुषे तस्वामि भाव संबंधेन अन्वये जाते तत्र विरुद्ध विभक्त्यन्त पद घटितस्यापि वाक्यस्य साधुत्वं सर्वैः प्रामाणिकैः अंगीकृतं वर्तते तदवत् खलु इदानीं यथा तत्र भेद संबंधेन अन्वये कृते सति विरुद्ध विभक्त्यन्त पद घटितस्यापि विशेष विशेषण भाव बोधक स्थले यथा साधुत्वम् अंगीकृतं तदवत् अस्माकम् अत्र अपि स्यात् इति आपादनम् यादृशं फलं क्वचित् प्रसिद्धं भवति तादृशस्य फलस्यैव क्वचित् आपत्तिर्भवति इति अस्माकं व्युत्पत्तिवाद ग्रन्थः घटो घटा इति प्रसंगे अत्र द्रोणो व्रीहि इदानीम् अस्माकं भेद संबंधेन विरुद्ध विभक्त्यन्त पदानां साधुत्वं दृष्टं तर्हि अत्रापि भेद संबंधेन अन्वयो भवति अत्रापि विरुद्ध विभक्त्यन्त पदानां साधुत्वं भवेत् इति कृत्वा द्रोणो व्रीहिम् आनय इति आपत्तिः कस्मिन् पक्षे यदा अस्माकं द्रोणपदार्थस्य प्रत्यार्थे परिमाणे पुनः परिमाणस्य
व्रीहौ परिच्छेद परिच्छेदक भावेन अन्वयः एवं च सामान्य विशेष यद्यपि अत्र चिन्तयन्तु श्रीमन्तः द्रोण सु व्रीहि द्रोण पदार्थः स्वप्रत्यार्थे अन्वेति प्रत्यार्थश्च व्रीहौ अन्वेति तर्हि एवं वक्तुं कश्चन शक्नोति न खलु अत्र द्रोण पदार्थस्य व्रीहौ अन्वयः द्रोण प्रातिपदिक उत्तरम यद्वर्तते अस्माकं विभक्ति सुविभक्ति वस्तु तदर्थाया वर्तते परिमाणम तस्य अन्वयो वर्तते न द्रोणस्य अन्वयो वर्तते कथं भवान् वदति द्रोण शब्दस्य व्रीहौ अन्वयः यतो हि लिखति प्रत्यार्थस्य प्रच्छेद परिच्छेदक भावेनिति मूलग्रन्थे उक्तः तदानीम् अत्र एवं तत्र समाधि वक्तव्या तत्र किमस्ति अस्माकं द्रोण शब्दस्य प्रत्यार्थे परिमाणे अभेद संबंधेन अन्वयो वर्तते तदभिन्नाभिन्नस्य तदभिन्नत्व नियमः इति कृत्वा द्रोणस्यापि तत्र परिच्छेदकत्व संबंधेन व्रीहौ अन्वयो भविष्यति अतः इदानीं भेद संबंधेन अन्वये जाते सति तत्र किम् आयाति द्रोणो व्रीहिम् इति प्रयोगापत्ति आन इति प्रयोगस्य आपादनं संभवति अतः तस्य वारणं कथं तदानीम् अस्माकं शब्दरत्ने लिखितम् अनविधानात् एव इत्यादिकं समाधानं अदा द्रोणो व्रीहिम् आन इत्यस्य आपत्तेः इदानीम् इयं क्वचित् प्रसिद्धस्य फलस्य क्वचित् आपादन कामग्रीवलात् अत्र आपत्तिः आगता तदेव वदति अतः अत्र अयं प्रयोगः आयाति अस्यापि प्रयोगस्य साधुत्वं भवेत् द्रोणो व्रीहिम् आनय परन्तु न केनापि प्रामाणिकैः अयं प्रयोगः साधुः इति अंगीकृतः वर्तते अतः प्रामाणिकः नाम्नायं खलु व्यवहारः अतः किं करणीयं तदा शब्दरत्नानुसारेण अनिविधानादेव अत्र वारणं करणीयम् इत्यरुचेः आह किञ्च एकः खलु दोषः आगतात्र तादृशदोष उत्तरम् इदानीं दोषान्तरं दीयते स च दोषः कः महान् दोषः अस्माकं तिङ्समानाधिकरणे प्रथमा तत्र तिङ्समानाधिकरणत्वं तिङ्वाच्यवाच्यत्वम् इति अस्माकं तिङ्समानाधिकरणे प्रथमा तिङ्वाच्यं यत् तदेव वाच्यं तस्मिन्नर्थे किं भवति प्रथमा भवति तिङ्वाच्यवाच्य यथा अस्माकं लिखति आचार्यः तदानीम् अस्माकम् आचार्येण लिखितं वर्तते किमागच्छति इदानीं तिङ्वाच्यवाच्यत्वम् युष्मद्विपदे समानाधिकरण स्थानिन्यपि मध्यमः अयं ग्रन्थः अवश्यमेव सर्वैः द्रष्टव्यः तत्र वर्तते अस्माकं भट्टोजीदीक्षितस्य विवरणं तिङ्वाच्यकारकवाचन युष्मति प्रयुज्यमाने अप्रयुज्यमाने मध्यमः तिङ्वाच्य कथयति कारकवाचन युष्मति एतावता तिङ्गः वाच्यं यदकारकं तस्थैव वाचकं यदि किं स्यात् अस्माकं युष्मद् भवति तदानीं मध्यम पुरुषः अतः उभयोः समानार्थकता भवेत् तिङ्वाच्य वाचकत्वम् आगच्छति अतः तिङ्गः यद् वाच्यं तस्थैव वाचकत्वं कुत्र भवेत् युष्मदि तदा मध्यम पुरुषः यदि अस्मदि तदा उत्तम पुरुषः तद्भिन्ने चेत् तर्हि अस्माकं प्रथम पुरुषः इति ग्रन्थस्य तात्पर्यम् अतः आचार्येण न खलु केवलं वार्तिककारेण तिङ्समानाधिकरणे प्रथमाङ्गीकृतः
इदम मपि अस्माकं महर्षिणा पाणिनिना अंगीकृतं वर्तते। अतः तदेव पाणिनिमतमेव उपस्थापयति वार्तिककारः तिङ् समानाधिकरणे प्रथमः स्पष्टप्रतिपत्तये। इदानीं द्रोण प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा अस्मिन् सूत्रे परिमाण पदेन कार्थः गृहीतः आचार्य भट्टोजी दीक्षितेन परिमाणे एव प्रथमा। तर्हि सूत्रं वदति परिमाणे प्रथमा, वार्तिक वचनं वदति अस्माकं तिङ् समानाधिकरणे प्रथमा। नहि तिङः वाच्यं परिमाणम्। तिङः वाच्यं किमस्ति? लः कर्मणि च भावे च कर्मकेभ्यः लस्थानिके प्रत्ययाः स्थान्यर्थाभिधान समर्थस्यैव आदेशता इति सिद्धान्तात् अस्माकं तिङः वाच्यं किं भविष्यति? कर्ता कर्म तच्च कारकम्। प्रथमा कं ब्रूते अर्थम परिमाण अर्थम। तरी नहीं तिङ् वाच्य वाच्यत्वम् आगत, तिङ् वाच्य वाचकत्वं नागतम्, तिङ् वाच्य वाचकत्वं नागतम्। तरी तिङ् वाच्य वाचकत्वाभावे कथं तत्र प्रथमा स्यात्? अतः इति महान् तत्र दोषः आगतः आचार्य भट्टोजी दीक्षितस्य मते। तदेव कथ्यते तिङ् समानाधिकरणे प्रथमा। तिङ् वाच्य वाचकात् किं भवति? अस्माकं प्रथमा भवति। तिङः वाच्यं किं भवति? कर्ता कर्म। अतएव तो आगच्छति प्रथमापि अस्माकं कारक विभक्ति। परन्तु तिङ् वाच्यं किन्न भवति? परिमाणं न भवत्येव, नास्ति अत्र किमपि मानम्। अतः तिङ् वाच्य वाचकत्वं तत्र नागतं। तिङ् वाच्य वाचकत्वं रूपं यत् सामानाधिकरणीयं तद् वाच्य वाचकत्वं रूपं तन्न आगतम् इति कृत्वा तिङ् समानाधिकरणे प्रथमा इति वार्तिक वचन विरोधात् खलु वयं जानीमः। इदानीं चिन्तयामः। वदति आचार्य नागेशः किं तत्र प्रातिपदिकार्थे प्रथमा आनीया। अयं च यः प्रातिपदिकार्थः प्रातिपदिकार्थे समग्रमपि कारकम् आगच्छति। तर्हि समग्रकारकान्तः पाति कर्तृकारकं वर्तते, कर्मकारकं वर्तते इति कृत्वा तिङ् समानाधिकरणं सम्भवति। अतः लिखति किंच तिङ् समानाधिकरणे प्रथमा इति वार्तिक एकवाक्यतया। इदानीं तिङ् समानाधिकरणे प्रथमा वार्तिकस्य अर्थः सा इदानीं यतो हि तिङ् समानाधिकरणं तिङर्था भिन्नार्था विधायकत्वम् इति। यथा मया तिङ् वाच्य वाचकत्वं कुत्रापि तिङ् उपादेया आपादकत्वम् एवं तिङ् समानाधिकरणस्य लक्षणं वर्तते। एकस्मिन् ग्रन्थे तिङ् वाच्य वाचकत्वम् उपलभ्यते, एकत्र ग्रन्थे तिङ् उपादेयापादकत्वम् उपलब्धं वर्तते। एवञ्च चन्द्रकलायाम् उपलभ्यते तिङर्था भिन्नार्था विधायकत्वं तिङ् समानाधिकरणम्। शब्दानां वैचित्रं वर्तते, अर्थे वैचित्रता नास्ति। समेषाम् अर्थानाम् एकेव अर्थः, एतेषां समेषां लक्षणानां तिङ् वाच्य वाचकत्वं वक्तव्यं वा, तिङर्था भिन्नार्था विधायकत्वं वा, तिङ्गा उपादेयं नाम तिङ्गाभिधेया विधायकत्वं वा, अभिधेयो नाम अर्था अविधायकत्वं नाम वाचकत्वम्। अतः तिङ्गाभिधेया विधायकत्वम् इति तिङ् समानाधिकरणं, तिङ् वाच्य वाचकत्वं तिङ् समानाधिकरणं, तिङर्था भिन्नार्था विधायकत्वं तिङ् समानाधिकरणम्
इदानीं तिङ् अर्थाभिन्नार्थाविधायकत्वं परिमाणे। अतः तत्र प्रथमा कथं स्यात् अनेन वाक्येन सा प्रातिपदिकात् लिङ्गपरिमाण परिमाणवचनमात्रे प्रथमा अथ सूत्रस्य यदा एकवाक्यता भविष्यति तस्मिन् पक्षे अस्माकम् अत्र परिमाणे प्रथमा कथमपि न संभविष्यति। यदि क्रियते चेत् तर्हि एकवाक्यता भंगापत्तिः वार्तिकवचनविरोधापत्तिः। तदेव कथयति अतः तिङ् समानाधिकरणे प्रथमा इति वार्तिक एकवाक्यतया भेदान्वये द्रोणो ब्रीहि इति अनिष्टम्। इदानीं चिन्तयन्तु भेदान्वये अभेदान्वये पक्षे न अनिष्टं। तदेव लिखितं यतो द्रोणो ब्रीहि अयं प्रयोगः आचार नागेशेनापि इष्टः वर्तते, सर्वैः प्रामाणिकैः इष्टो वर्तते, तस्य तात्पर्यं किञ्चित् अन्यत्। परन्तु अतएव कथित भेदान्वय पक्षे भेदान्वयनां परिच्छेद परिच्छेदक भाव पक्षे तत्र किं भविष्यति अस्माकं शाब्दबोधः एवं न स्यात्। तदेव कथयति भेदान्वय पक्षे इति भेदान्वयेनां परिच्छेद परिच्छेदक भाव अन्वय पक्षे द्रोणो ब्रीहि इति अनिष्टम्। अयं प्रयोगः अनिष्टः। अनिष्टं वाक्यं नपुंसकलिंग वाक्यं अद्यार्थ वक्तव्यं। द्रोणो ब्रीहि इति अनिष्टं वाक्यम्। इदं वाक्यम् अनिष्टं वर्तते, न इष्टार्थं ब्रूते। कः इष्टो अर्थः? तिङ् समानाधिकरणे प्रथमा एतद् एकवाक्यतापन्नतयः यः अर्थः अस्माकम् इष्टः अभेदेनैव अर्थः अत्र इष्टः। अतः अभेदस्तुऽत्र बाधितः। तादृशा बाधसत्याम् अस्माकं किं भविष्यति? लक्षणा तदानीं करणीया भविष्यति नागे सम्मते इत्यपि अग्रे समायाति। तदेव इदानीं कथयति। इदानीम् अस्माकं किं कथयति? तिङ् समानाधिकरणे प्रथमा अत्र वार्तिकद्वारा अयं प्रयोगः भेदान्वय पक्षे इदं वाक्यम् अनिष्टम्। तदानीम् इदानीं भट्टोजीदीक्षितस्य आचार्यस्य मते दोषः उद्भावितः। अतः मूलोक्तिरीति न साध्वी वर्तते। अतः मूलोक्तिरीत्या इदं द्रोणो व्रीहि इति प्रयोगः वाक्यम् अनिष्टम्। अतः प्रत्युत तिङर्थे एव अन्वयः इति साधुत्वं वार्तिकाल् लभ्यते। अतः यदा तिङर्थे अन्वये क्रियते तदानीं परिमाणे न क्रियते, उभयोर्विरोधः भवति। अतः तत्र एवं रीत्या तिङ् समानाधिकरणे प्रथमा वार्तिकवचनस्य विरोधात् अतः तत्र प्रातिपदिकार्थे प्रथमा करणीया। इदानीं प्रातिपदिकार्थे प्रथमा क्रियते तर्हि अपरः न्यायः विरोधं भजते। कः? तदानीं नामार्थे अभेदात् संबन्धस्य अव्युत्पन्नत्वात्। तदानीं तत्र किं करणीयं खलु? तत्र लक्षणा करणीया, अर्थात् द्रोणपरिमिता भिन्नो ब्रीहि इति शाब्दोबोधः करणीयः। इदानीं कैयटमतमुपस्थापयति। न च इतः आरभ्य अग्रे कैयटमतस्य उपस्थापनं। तत्र कैयट किं करोति? परिमाणग्रहणं सार्थक्यं कैयटेन कथं कृतं तदेव इदानीं निरूपयति। न च यदा परिमेये द्रोणादि शब्दानां वृत्तिः वर्तनं वाचकत्वं यदा यस्यां वेलायां यस्याम् अवस्थायां परिमेये यथा द्रोणो व्रीहिः, अत्र परिमेयः व्रीहिः, द्रोणः परिमापकः। यदा द्रोणशब्दः लक्षणया परिमेये वर्तते
यथा सिंहो माणवकः चिन्तयन्तु सिंहो माणवकः सिंहो देवदत्तः सिंहो यज्ञदत्तः अत्र कथं प्रथमा इति अत्रैव आयाति कथम अत्र तदानीं तथा तत्र तथैव अत्र इति नागेशः उदाहरणरूपेण वक्ष्यति इदानीं या पंक्ति वर्तते न च यदा परिमेये यस्याम् अवस्थायां यस्मिन् काले परिमेये द्रोणादि शब्दानाम् अस्माकं द्रोण आडक इत्यादि शब्दानां वृत्ति नाम किं वर्तते परिमेये वर्तते वाच्यता संबंधेन द्रोणादि शब्द तरी परिमेयाः पदार्थाः नाना यतः द्रोणेन द्रोण परिमापकेन यथा व्रीहि परिमीयते परिच्छिद्यते तथैव चणकोऽपि गौधूमः अपि इति कृत्वा परिमेयाः पदार्थाः अस्माकं नानाभूता सम्पन्नाः ते च सर्वेऽपि अनियताः अनियतत्वात् नियतत्वाभावात् प्रातिपदिकार्थेन प्रथमा न समायाति लिंगग्रहणेनापि प्रथमा न समायाति अतः परिमाणग्रहणं कर्तव्यम् इति वदति अस्माकं कैयटः तं मतमपि इदानीं तस्य मतमपि खण्डयति इति यदा च परिमेयो नाम यस्य परिच्छेदः क्रियते तौल्यं क्रियते यथा अस्माकं तुलाद्वारा चणकस्य तौल्यं क्रियते तदानीं चणकः परिमेयः यदा गौधूमस्य तर्हि गौधूमः परिमेयः यदानीं शर्करायाः तदानीं शर्करा परिमेया एवं तत्र कल्पना तर्हि एते परिमेयपदार्थाः नाना सन्ति सर्वेपि अनियतः जाताः नियतोपस्थितत्वाभावात् तत्र प्रातिपदिकार्थेन प्रथमा न भवति तत् प्रथमा करणाय परिमाणग्रहणं कर्तव्यम् अर्थात् भट्टोय दीक्षितस्य मते परिमाणशब्दः कर्म व्युत्पत्त्यर्थकः परिमीयते यत् परिमाणम् परिमापयति इति न परिमीयते इति कर्मण व्युत्पत्ति तस्मिन् पक्षे इति दोषः समायाति अतः इदम् अवश्यमेव चिन्तनीयं न अत्र परिमेयः वर्तते सूत्रे लिखति किं परिमेये द्रोणादीनां एतावता परिमाणशब्दस्य परिमीयते यत् तत् परिमाणम् एवं व्युत्पत्ति यदा क्रियते तस्मिन् कल्पे कैयटस्य मतम् आयाति परिच्छिन्नति इति परिमिमते इत्यादि कल्पे न अतएव न च यदा परिमेये द्रोणादीनां वृत्ति तदा तस्य अनेकत्वेन तस्य नाम परिमेयस्य अनेकत्वेन गौधूमत्वेन चणकत्वेन शर्करात्वेन व्रीहित्वेन अनेकत्वेन परिमाणमात्रपरत्वे एवं कदा किं करोति परिमेयान्नपि बोधयति कदाचित् परिमाणमपि परिच्छेदकं बोधयति तदानीं नियतं वा अनियतं वा इदानीम् अनियतं यथा तटः किं करोति पुंस्त्वं ब्रूते तटिः स्त्रीत्वं ब्रूते तटं नपुंसकत्वं ब्रूते एते सर्वेपि अर्थाः खलु अस्माकम् अनियताः सन्ति न नियताः सन्ति तद्वत् तदेव इदानीं परिमाणमात्रपरत्रमात्रं पदं योजयति यदा द्रोणशब्दः परिमेयं न ब्रूते परिमाणमात्रं परत्वेनां वाचकत्वे तदानीं किं कथयति इदानीं यदा परिमाणमात्रं वाचकत्वे तदा परिमेयान् न ब्रूते इति कृत्वा अनियताः इति अर्थाः सम्पन्ना अनियतत्वात् तत् प्रथमा न प्राप्नोति तदर्थं तत्र परिमाणग्रहणम् आचार्येण महर्षिणा पाणिनिना तत्र कृतं वर्तते सूत्रे इति तस्य आशयः परिमाणमात्रपरत्वेन तदबोधनेन च अतः तस्य यदा बोधो जायते व्यभिचारात् मेयस्य इदानीं व्यभिचारो जातः व्यभिचार पदार्थः भवन्तः जानन्ति एव तत्र
व्यभिचारः अस्माकं किं करोति? व्यभिचारदोषा व्याप्तिं खण्डयति। यतो हि एतेषां मते कः प्रातिपदिकार्थपदेन अर्थः गृहीतास्ति? एतस्यापि आचार्यस्य मते नियतोपस्थितिकः प्रातिपदिकार्थाय एव अंगीकृतः वर्तते। केन? आचार्य भट्टोजी दीक्षिते न यथा स्वीकृतः तथैव कैयटेन। अतएव एतस्यापि मते किमागच्छति अस्माकं? व्यभिचारः। यतः तत्र अस्य प्रातिपदिकस्य व्याप्यता निरूपित व्यापकतावत् उपस्थित विषयी भूतोऽर्थः प्रातिपदिकार्थः। यथा अस्माकं चिन्तयन्तु द्रोण वर्तते। द्रोण शब्दस्य एकः खलु अर्थः गौधूमः परमेह रूपः, अपरः चणकः, अपरः अस्माकं शर्करा। इदानीं यदा स्वजन्य श्रावण प्रत्यक्ष समवायित्व संबंधेन यस्मिन् आत्मनि अस्माकं द्रोणशब्दो न तत्र द्रोण प्रातिपदिकं वर्तते। तस्मिन् आत्मनि गौधूमस्य उपस्थितिः जाता। कस्य उपस्थितिर्न जाता? चणकस्य उपस्थितिर्न जाता। तर्हि किन्नां व्यापकता बति उपस्थितिः न जाता। एतावत् स्वासमानात्वं तत्र व्याप्यं तदधिकरणं वर्तते अस्माकम् आत्मा तस्मिन् कस्य अभावः वर्तते? इदानीं चणक विषयिणी उपस्थितिर्नास्ति। तत्प्रतियोगित्वम् उपस्थितौ अप्रतियोगित्वं नागतम् इति कृत्वा तत्र व्यभिचारः आगतः। व्यभिचारात् तत्र नियतोपस्थितिकः न व्यापकत्वं नागतम्। यथा पर्वतो धूमवान् बह्नेः इत्यत्र व्यभिचारः उद्भाव्यते तार्किकैः। तत्र किमस्ति? पर्वतो धूमवान् बह्ने इत्यत्र साध्यो धूमः, साध्याभावः धूमाभावः, तदधिकरणम् अस्माकम् अयोगोलकं तत् वर्तते बह्निः। तत्र अवृतत्वं नास्ति, वृतत्वमेव वर्तते। अतः साध्याभावः अवृतत्वरूपा तत्र व्याप्तिर्न गता इति कृत्वा व्यभिचारः आगच्छति। तथैव अस्माकम् इदानीम् अत्र व्यभिचारः आगतः। व्यभिचारः किं करोति? कार्यकारणं प्रतिबन्धं करोति। कार्यकारणभावस्य प्रतिबन्धकं भवति, व्याप्ते प्रतिबन्धकं भवति इति कृत्वा इदानीं व्यभिचारात् मेयस्य तदेव लिखति। नागेशस्य अयं पक्षः नः, प्रवृत्ति तदाश्रयपक्षः। इदानीं तस्य मतस्य इदानीम् अनुवादं करोति। व्यभिचारं मेयस्य नियतोपस्थितत्वाभावेन। इदानीं यः मेयः वर्तते, का गौधूमादयः मेयपदार्थाः तेषां नियतोपस्थितत्वाभावात्। नियतोपस्थितत्वाभावेन यतः नियतोपस्थितत्वस्य अभावः अतएव अप्रातिपदिकार्थः। यतः अप्रातिपदिकार्थः अतः परिमाणग्रहणं सार्थकम् इति कैयटः हेतुमतभावः इति। मेयस्य नियतोपस्थितत्वाभावेन अप्रातिपदिकार्थत्वात्। यतः मेयः अन्यतोपस्थितिकः अतएव अप्रातिपदिकार्थः। यतः अप्रातिपदिकार्थः अतः तत्प्रथमा न सिद्धा, तत्प्रथमाकरणाय लिंगग्रहणम् आवश्यकम् इति। नियतोपस्थितत्वाभावेन अप्रातिपदिकार्थत्वात् असिद्धौ अर्थात प्रथमायाः असिद्धौ प्रथमा इदानीं नागच्छति। अतः कर्मव्युत्पत्त्या प्रमेयार्थकं परिमाणग्रहणं कैयटोक्तं युक्तम् इत्यपि न युक्तम्। कथयति कैयटेन यद् परिमाणग्रहणं प्रमेयार्थकं वर्तते, प्रमेयार्थ तदर्थम् अत्र परिमाणग्रहणं कैयटेन युक्तं तदपि यद् युक्तं तद् इति न वाच्यं न युक्तं वर्तते। कुतः? एवं यदा कश्चन वदति तदानीं किं भविष्यति? सिंहो माणवकः इति खलु वर्तते प्रयोगः। तर्हि इदानीं सिंहो माणवकः, सिंहो देवदत्तः, सिंहो यज्ञदत्तः। तर्हि सिंहशब्दः स्वजन्म श्रावण प्रत्यक्ष समवायित्व संबंधेन यस्मिन् आत्मनि वर्तते तस्मिन् आत्मनि एकस्य सिंहरूप अर्थस्य वा माणवकरूप अर्थस्य वा देवदत्त अर्थस्य वा एकस्यैव अर्थस्य उपस्थितिः। अत्र कथं प्रथमः? अत्रापि व्यभिचारः वर्तते। अत्र कथं प्रथमः? अत्र तु कश्चन उपायोऽपि न वर्तते। यथा तत्र यदि एवं
कैयटेन उच्यते तर्हि कैयटमते सिंहो माणवकः इति प्रयोगा च सिद्धिर्न भविष्यति इति वाक्य घटितं यद् सिंह तस्मात् प्रथमा नागमिष्यति यतो इदानीं सिंह शब्दः अनेकार्थकः सिंहो माणवकः इदानीं माणवकम् अर्थं ब्रूते सिंह शब्दः सिंहो देवदत्तः तदानीं सिंह शब्दात् देवदत्तं ब्रूते इति कृत्वा इति सर्वेपि तत्र प्रमेयवत् अर्थात परिमेयवत् इति सर्वेपि अर्थाः अन्यतः जाता तत्र तु परिमाणग्रहण सामर्थ्यात् प्रथमा अत्र प्रातिपदिकार्थेनापि प्रथमानागमिष्यति लिंगग्रहणापि प्रथमानागमिष्यति सिंहो माणवकः वाक्घटक सिंह प्रातिपदिकम् एवञ्च वचनग्रहणापि न वचनात् न आगमिष्यति तर्हि कस्मात् तत्र प्रथमा न संभवति तदेव कथयति सिंहो माणवकः इत्यस्य नाम इत्यादेः असिद्ध्यापत्तेः अत्र सिंह सदृश प्रातिपदिकतया अतः कस्यापि अर्थस्य नियतोपस्थितिर्न वर्तते अतः अत्र प्रथमा न भविष्यति अतः किं करणीयं न परिमाणग्रहणं प्रमेय अर्थकः अपि तु परिमाणग्रहणं परिमाणार्थकाय इति कथयति इति वद तद्वद् अस्यापि यथा सिंहो माणवकः यः उपायः भवद्भ्या क्रियते सिंहशब्दस्य लक्षणा कुत्र भवति तदानीं चिन्तयन्तु इदानीं पूर्वम् आगतमस्ति पूर्वं लक्षणा तत्र भवति पूर्वं पदं भवेत् तदनन्तरं प्रातिपदिकसंज्ञा तदनन्तरं पदं तदनन्तरं पदान्तरेण सह प्रयोगः तदनन्तरं पदार्थोपस्थितिः तदनन्तरम् उभयोः पदार्थयोः संसर्गः तदानीं संसर्गानुपपत्तिः तदानीं लक्ष्यार्थः तदानीं तत्र लक्षणा इति धारा वर्तते परंपरा वर्तते पदार्थानां लक्षणापर्यन्तं गमनाय तर्हि प्रातिपदिक यद्वर्तते सिंह शब्दः यतो पदे लक्षणा न तु प्रातिपदिके एतावता अतः किमागच्छति अस्माकं यदा पदान्तरेण सह प्रयोगः तदानीम् अस्माकं लक्षणा आगच्छति ततः प्राक् शक्यार्थमादाय यथा सिंहो माणवकः इत्यत्र प्रथमा भवति तथैव पूर्वं द्रोणरूप शक्यार्थमादाय अत्र प्रथमा भविष्यति तदनन्तरं व्रीहिपदार्थेन सह पदेन सह प्रयोगे सति द्रोणाभिन्ना ब्रूहि इत्यर्थः बाधितो वर्तते अतः द्रोणशब्दस्य द्रोणपरिमिते लक्षणा करणीया तदानीं तत्र द्रोणपरिमिताभिन्नो व्रीहि अर्थः भवति यथा सिंहपूर्वं सिंहशब्दस्य प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् प्रथमा पुनः माणवकेन सह प्रयोगः प्रयोगानन्तरं तत् उभयोः वाच्यार्थयोः उपस्थितिः द्वयोः अन्वयः कल्पनीयः इदानीम् अन्वयः अनुपपन्नः अतः सिंहशब्दस्य माणवके लक्षणा करणीया अर्थात् अस्माकं नये लक्षणा सक्यतावच्छेदक आरोपेव तथा सिंहत्वारोपः करणीयः माणवके तथैव द्रोणत्वम् आरोपः करणीयः व्रीहौ इति अतः तद् अस्यापि सिद्धे स्यात् तदा कथयति तर्हि नियतोपस्थितिका अयम् अस्माकं प्रातिपदिकार्थः तस्य का गति भविष्यति तद नियमांशनिमेषे मानाभावाच्च तादृशनियतोपस्थितिका प्रातिपदिकार्थः इत्याकारकजा प्रातिपदिकनिष्ठ व्याप्यता निरुव्यापकता उपस्थितिविषयीभूतो अर्थः प्रातिपदिकार्थः इत्यस्मिन्नर्थे किमपि मानं नास्ति लिंगग्रहणं परिमाणग्रहणं यद् वर्तते तत्तु मानं प्रवृत्तिनिमित्त तदाश्रये वर्तते अतः नियमांशनिमेषे मानाभावात् तस्मात् नियतोपस्थितिका प्रातिपदिकार्थः न अस्माकं प्रातिपदिकार्थपदेन लभ्यते तत्र प्रमाणाभावात् यानि प्रमाणानि लिंगादीनि सन्ति तानि तु अस्माकं प्रवृत्तिनिमित्त तदाश्रय इत्यस्मिन् पक्षे सन्ति अस्मिन् पक्षे अतः नियमांशनिमेषा मानाभावात् तस्मात् नास्ति यत्र कश्चन व्यभिचारादिकदोषः तस्मात् कैयटस्यापि मतं न साधु आचार्यभट्टोजीदीक्षितस्यापि मतं न साधु अत्र परिमाणग्रहणं किमर्थं प्रातिपदिकार्थे प्रथमाकरणाय आचार्यनागेशस्य अनुसारेण
तत् परिमाणग्रहणं कृतं वर्तते। इदानीं द्रोणो व्रीहि नागेशे रीत्या द्रोणशब्दस्य द्रोणपरिमिते लक्षणा तदानीं द्रोणपरिमिता भिन्नो व्रीहि भविष्यति। द्रोणशब्दस्य व्रीहौ तत्र लक्षणं किं भविष्यति? द्रोणपरिमिते लक्षणा तदानीं द्रोणशब्दः अभेदसम्बन्धेन कुत्र व्रीहौ अन्वेति। अतः द्रोणत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न द्रोणनिष्ठाया प्रकारता तद प्रकारता निरूपिताया बृहत्वावच्छिन्ना विशेषता तद विशेषताकशाली शाब्दबोधः द्रोणो व्रीहि इति शब्दात् भवति इत्यलम्।